अस्य श्रीनृसिंहद्वादशनामस्तोत्रमहामन्त्रस्य वेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीलक्ष्मीनृसिंहो देवता श्रीलक्ष्मीनृसिंहप्रीत्यर्थे जपे विनियोगः। प्रथमं तु महाज्वालो, द्वितीयं तु उग्रकेसरी, तृतीयं वज्रदंष्ट्रश्च, चतुर्थं तु विशारदः, पञ्चमं नारसिंहश्च, षष्ठः कश्यपमर्दनः, सप्तमो यातु हन्ता च, अष्टमो देववल्लभः, ततः प्रह्लादवरदो, दशमोऽनन्तहस्तकः, एकादशो महारुद्रः, द्वादशो दारुणस्तथा, द्वादशैतानि नामानि नृसिंहस्य महात्मनः। मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं, क्षयापस्मारकुष्ठादि तापज्वरनिवारणं, राजद्वारे महाघोरे सङ्ग्रामे च जलान्तरे, गिरिगह्वारकारण्ये व्याघ्रचोरामयादिषु, रणे च मरणे चैव शमदं परमं शुभं, शतमावर्तयेद्यस्तु मुच्यते व्याधिबन्धनात्, आवर्तयन् सहस्रं तु लभते वाञ्छितं फलम्। इति श्रीनृसिंहद्वादशनामस्तोत्रम्।